पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् हरि ओम श्री गुरुभ्यो नमः। हरि ओम। महावाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्चिदं भ्रमापहम् विराजमान देशिकं भजेह राममद्वयम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् ततो वानरराजेन वैरानुकतनं प्रति रामायावेदितं सर्वम् प्रणयाद्दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवशङ्कितश्चासीत् नित्यं वीर्येण राघवे राघव प्रत्ययार्थं तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्समयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम्। सर्वं श्रीकृष्णार्पणमस्तु। महान् सन्तोषः। उत्तमम्। इदानीम् अहं शेर् करोमि। वयं रघुवंशस्य द्वितीयसर्गे कविः यत् वर्णयति तस्मिन् विषये वयं पठन्तः स्मः। दिलीपः तस्य पत्न्या सह सुदक्षिण्या सह गुरोः मार्गदर्शनेन नन्दिन्याः सेवां करोति स्म। किमर्थम् इत्युक्ते दिलीपस्य सन्तानप्राप्तिः नास्ति। सन्तानं द्वौ इष्टवन्तौ। अतः किं करणीयं, किमपि दोषः अस्ति वा, तस्य निवारणं कथं भवति इति वसिष्ठस्य समीपे प्रार्थितवन्तः। वसिष्ठः दिलीपस्य कुलगुरुः। सः उक्तवान्, अत्र मम आश्रमे नन्दिनी अस्ति, सा कामधेन्वाः पुत्री, तस्याः सेवां करोतु। सेवां करोति चेत् किमपि दोषः अस्ति चेत् तस्य निवारणं भवति इति सः उक्तवान्। अतः दिलीपः सुदर्शन्या सह नन्दिन्याः सेवां करोति स्म। 21 दिनानि गतानि। 22 दिने सा धेनुः नन्दिनी एकां गुहां प्रविष्टवती। तस्मिन् समये एकः सिंहः तस्याः उपरि आक्रमणं करोति। अनन्तरं नन्दिनी क्रन्दनं करोति। दिलीपः तं दृष्टवान्। दिलीपः सिंहं मारयितुं तस्य तूणीरात् एकं बाणं स्वीकर्तुं प्रयत्नं कृतवान्, किन्तु तस्य
करः स्तब्धः जातः। तदा सिंहः उक्तवान्, अहं सामान्य सिंहः नास्मि, अहं शिवस्य किङ्करः अस्मि। एतं वृक्षं पालयितुं अहं नियुक्तो अस्मि। साक्षात् परमेश्वरः शिवः अनन्तरं पार्वती द्वयोः आज्ञानुसारम् अत्र अहं एतस्य वृक्षस्य पालनं कुर्वन् अस्मि। कोऽपि प्राणी अत्र एतस्य प्राङ्गणे आगच्छति चेत् तं मारयित्वा अहं खादामि, तदेव मम भोजनं भवति। अतः भवान् किमपि कर्तुं न शक्नोति, भवतः आयुधानि मम उपरि किमपि न कुर्वन्ति, भवान् प्रतिगच्छ। अनन्तरं भवान् गुरुभक्ति दर्शितवान् एव, इदानीं यत् शस्त्रेण रक्षितुं न शक्नोति तस्मिन् विषये चिन्ता मास्तु। अनन्तरं भवतः पराक्रमविषये तद् दोषाय न भवति, भवान् प्रतिगच्छतु इति सिंहः उक्तवान्। तं दिलीपः श्रुतवान्। दिलीपः इदानीं वदति, स त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद, दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः। अत्र सन्धिविच्छेदं कुर्मः। सः त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद, दिन अवसान उत्सुक बालवत्सा विसृज्यतां धेनुः इयं महर्षेः। अत्र स त्वं, तत्र एक विसर्गसन्धि अस्ति। सकारात् परे विद्यमान विसर्गस्य लोपः भवति। अनन्तरं त्वं मदीयेन, तत्र एक अनुस्वारसन्धि अस्ति। पुनः शरीरवृत्तिं, तत्रापि एक अनुस्वारसन्धि अस्ति। निर्वर्तयितुं प्रसीद, पुनः तत्र अनुस्वारसन्धिः अस्ति। विसृज्यतां, तत्रापि एक अनुस्वारसन्धि अस्ति। दिन अवसान, अत्र सवर्ण दीर्घसन्धि अस्ति। दिन अवसान, दिनावसान। अनन्तरं दिनावसान उत्सुक, अत्र अकार उकारयोः गुणप्राप्तिः, ओ इति गुणादेशः, गुणसन्धिः। अनन्तरं धेनुः इयम्, अत्र विसर्गसन्धिः अस्ति। विसर्गस्य स्थाने रेपः आदेशः। महर्षेः, अत्र महर्षेः, अत्र एक गुणसन्धिः अस्ति। अकार ऋकारयोः एक गुणसन्धिः अस्ति। महर्षेः। अस्तु, अस्मिन् श्लोके दिलीपः किं वदति इत्युक्ते, सः सिंहः पूर्वश्लोके पूर्वम् उक्तवान्। पूर्वश्लोके इति न, मध्ये केचन श्लोकाः त्यक्ताः। कारणं चित्रश्लोकानाम् अध्ययनमेव अत्र भवति इति कारणात्। इदानीं सिंहः धेनुः आक्रमणं कृतवान्, न त्यजति। अनन्तरं तं मारयितुं दिलीपः प्रयत्नं कृतवान्, स्वस्य बाणं स्वीकृत्य तं मारयितुं। तद् न अभवत्। कारणं तस्य हस्तः स्तब्धः जातः। अनन्तरं सः उक्तवान्, सिंहः स्वस्य विषये, इदानीं भवान् प्रतिगच्छतु, भवान् किमपि कर्तुं न शक्नोति, अतः अहम् एतं धेनुं खादामि इति उक्तवान्। तदा दिलीपः प्रत्युत्तरं वदति। स किम् उक्तवान् इत्युक्ते, अहम् अवगच्छामि, अद्य धेनुः भवतः भोजनार्थं
भवान् आक्रमणं कृतवान्, पुनः एषा धेनुः भवतः अङ्गणे आगतवती इति अपि अहम् इदानीं ज्ञातवान्। अनन्तरं भवान् शिवेन नियुक्तः इति कारणात् तत्र अहं किमपि कर्तुं न शक्नोमि। किन्तु एकम् अहं वदामि, भवतः बुभुक्षा अस्ति, बुभुक्षा निवारणार्थं धेनुं खादितुं भवान् इच्छति। अतः कृपया भवान् धेनुं त्यजतु, मम शरीरम् अहं भवते ददामि, भवान् मां खादतु, तेन भवतः बुभुक्षायाः निवारणं भवति। अनन्तरं ऋषेः धेनुः अपि रक्षिता भवति इति दिलीपः अस्मिन् श्लोके उक्तवान्। अनन्तरम् अन्य एकं कारणमपि अस्ति। प्रथमम्, एषा धेनुः महर्षेः वसिष्ठस्य धेनुः। द्वितीयः, एतस्याः एकः वत्सः अत्र गोष्ठे बद्धः अस्ति। सः सायङ्काले कदा मम माता आगच्छति, अहं क्षीरं पिबामि इति बहु उत्कण्ठितः अस्ति। अतः उत्सुकः अस्ति, मातुः आगमनं प्रतीक्षमाणः अस्ति सः। अतः लघुबालः, लघुवत्सः, कृपया धेनुं नन्दिनीं त्यजतु इति अस्मिन् श्लोके दिलीपः वदति। पुस्तके दत्तमस्ति अन्वयः, तदेकवारं अहं पठामि। सः त्वं मदीयेन देहेन शरीरवृत्तिं निर्वर्तयितुं प्रसीद, दिनावसानोत्सुक बालवत्स, महर्षेः इयं धेनुः विसृज्यताम्। अत्र अन्वयः अनन्तरं पदविभागः द्वयोः मध्ये पश्यामः चेत् समानपदानि एव सन्ति, किन्तु क्रमः भिन्नः भवति। तावदेव अन्वयमध्ये यथा वाक्येषु वयं पदानां एकक्रमम् आनयामः, तादृशक्रमेण अत्र अन्वयमध्ये भवति। किन्तु पदविभागमध्ये यथा श्लोके सन्धियुक्तपदानि सन्ति, तेषां सन्धि विभजनं कृत्वा अत्र पृथक् पृथक् स्थापितमस्ति। अत्र केन कारणेन अत्र क्रमे भेदः भवति इत्युक्ते, श्लोके छन्दमनुसृत्य पदानि भवन्ति, अतः पदानि इतस्ततः भवन्ति। कारणं छन्दसः रक्षणम् आवश्यकं तत्र। किन्तु वाक्यमध्ये छन्दविषयः एव नास्ति। अतः अर्थावगमनार्थं यदा वयं सामान्यतया वाक्यं लिखामः, तादृशं गद्यरीत्या अत्र अन्वयमध्ये भवति। तदेव अत्र भेदः। अस्तु, इदानीम् अत्र एकैक पदस्य विषये किञ्चित् वदामि। सः त्वं मदीयेन मम शरीरवृत्तिं, शरीरवृत्तिः इत्युक्ते इदानीं तस्य बुभुक्षा, वृत्तिः इत्युक्ते जीवनं, शरीरस्य जीवनम् इति अर्थे। किन्तु अस्मिन् सन्दर्भे जीवनं कथं भवति इत्युक्ते अत्र भोजनेन एव तस्य जीवनं भवति। अनन्तरं सः भोजनार्थम् अन्यत्र यत्र कुत्रापि न गच्छति। कारणं सः बहिः गच्छति चेत् तस्मिन् समये किमपि एकः गजः आगत्य वृक्षस्य नाशं करोति चेत् कष्टाय भवति। अतः सर्वदा अत्र वृक्षस्य रक्षणं कुर्वन् सिंहः अस्ति। यदा कदापि किमपि एकः प्राणी, मृगः तत्र वृक्षस्य समीपे आगच्छति चेत् तं मारयित्वा खादति। अतः तदेव तस्य जीवनं। नो चेत् भोजनं विना सः मरणं प्राप्नोति सिंहः। अतः सः उक्तवान् अत्र मम शरीरवृत्तिम्, अत्र बुभुक्षा निवारणार्थम् इति चिन्तयामः। शरीरवृत्तिम्, इदानीं तस्य बुभुक्षा अस्ति, तस्य निवारणार्थम् एषः सिंहः धेनुं खादितुम् इच्छति। अतः देहेन, शरीरेण निर्वर्तयितुम्। अत्र पूर्वस्मिन् श्लोके
निवर्त इति आसीत् निवर्तस्व निवर्त इत्युक्ते गच्छतु इति अर्थे आसीत् तत्र अत्र निर्वर्तयितुम् इत्युक्ते अत्र साधयितुं निर्वर्तनम् अतः किञ्चित् भेदः अस्ति महान् भेदः अस्ति निवर्त निर्वर्त निर्वर्त इति उच्चारणं करोतु निर्वर्तयितुं साधयितुम् इति अर्थे भवति कथं साधयितुं भवत् सिंहं प्रति दिलीपः वदति भवतः बुभुक्षा अस्ति अहम् अवगच्छामि बुभुक्षा तस्य निवारणं साधयितुं मम देहम् अहम् अर्पयामि अतः मां खादतु प्रसीद प्रसीद इत्युक्ते अनुग्रहं करोतु इति प्रार्थयति बार्टर् धेनोः शरीरं त्यजतु मम शरीरं स्वीकरोतु मां खादतु धेनुं त्यजतु इति एक बार्टर् करोति अत्र एक्स्चेञ्ज् अनन्तरं दिनावसान उत्सुक बालवत्स समस्तपदं दिनावसान इत्युक्ते सायङ्काले एक बालवत्स अस्ति लघु पुत्रः अस्ति नन्दिन्याः सः उत्कण्ठिता भवति कदा मम माता आगच्छति कारणं सः बुभुक्षितः भवति कदा मम माता आगच्छति कदा अहं क्षीरं पिबामि इति तादृशस्थितिः मध्ये एकः वत्सः अत्र गोष्ठे अस्ति विशेषे गोष्ठे अस्ति अतः विसृज्यतां कर्मणि प्रयोगः इयं धेनुः विसृज्यताम् अनन्तरं एषा धेनुः महर्षेः धेनुः अस्तु अत्र किमपि पदस्य विषये किमपि सन्देहः अस्ति वा विसृज्यताम् इत्युक्ते त्यजतु मोचयतु इति अर्थः मुच्यताम् लोट् प्रयोगः कर्मणि प्रसीद अनुग्रहं करोतु प्रसीद अस्तु अनन्तरम् अत्र तात्पर्यम् अस्ति अथवा प्रतिपदार्थं पठित्वा अनन्तरं तात्पर्यम् अहं पठामि एकैक पदस्य विषये किञ्चित् वदामि प्रसीद सद् धातु किन्तु तस्य सद् धातु प्र उपसर्गबलात् एतत् प्रार्थना इति भवति सीदन्ति मम गात्राणि इति भगवद्गीतायां तदपि सद् धातु एव सीदति तत्र कम्पनं भवति इति अर्थे अत्र प्रसीद प्र उपसर्गबलात् अर्थपरिवर्तनं भवति अत्र मम अनुग्रहणं करोतु अनुग्रहाण इति अर्थे भवति एक उपसर्ग पूर्वम् आगच्छति चेत् अर्थस्य परिवर्तनं भवति कदाचित् विपरीतं भवति कदाचित् नूतन अर्थम् आनयति एतत् सर्वं वयं पठितवन्तः एव कः प्रसीदः त्वं सिंहः प्रसीद अत्र एक बार्टर् एक्स्चेञ्ज् मदीयेन देहेन स्वस्य शरीरेण कस्य दिलीपस्य शरीरेण भवतः बुभुक्षायाः निवारणं करोतु इति सः प्रार्थयति कः प्रार्थयति दिलीपः प्रार्थयति कं प्रार्थयति सिंहं प्रार्थयति निर्वर्तयितुं उपसर्गः वृत् धातु वर्तते वृत् धातु निच् अनन्तरं तुमुन् इति कदा अव्ययं निर्वर्तयितुं साधयितुं निवर्तयितुं टु लीव् नाट् टु डू समथिङ्ग् अत्र पश्यतु निर्वर्तयितुम् इत्युक्ते डू समथिङ्ग् टु डू समथिङ्ग् निवर्तयितुम् इत्युक्ते अत्र नाट् टु डू समथिङ्ग् पूर्णतया आपोसिट् मीनिङ्ग् भवति अतः जागरूकतया अत्र रेपस्य विषये अवधानं भवतु शरीरवृत्तिं वृत्तिजीवनम् अत्र देहपोषणम् इति अर्थे भवति विसृज्यताम् मुच्यतां पुनः कर्मणि प्रयोगः पैसिव् कन्स्ट्रक्शन् मुच्यताम् दिनावसानं सायङ्कालः दिनस्य अवसानं महर्षेः वसिष्ठस्य मदीयं मम इदं मदीयं
मम अयं मदीयः मम इयं मदीया तद्धितपदं च इति एक तद्धितप्रत्ययः अस्ति। अस्तु इदानीं तात्पर्यं अत्र मया किञ्चित् लिखितमस्ति तदपि पठामि अनन्तरं पुस्तके दत्तमपि पठामि। सिंह त्वं मम देयेन स्वबुभुक्षायाः शान्तिं कृत्वा मम अनुग्रहं करोतु। इमां महर्षेः धेनुं मुञ्च यतः आश्रमे अस्याः बालवत्सः बद्धः अस्ति। सः वत्सः मम माता सायंकाले आगमिष्यति इति उत्कण्ठितः बुभुक्षितः च अस्ति। अतः धेनुं त्यजतु। एदेव अस्य श्लोकस्य भावार्थः अथवा तात्पर्यं। पुस्तके दत्तमस्ति, अहं पठामि। पुस्तकम् आङ्ग्लपुस्तकं पुटसङ्ख्या 126 पाठः षष्ठः पाठः। तात्पर्यं दिलीपः उक्तवान् यदि क्षुधायाः शान्तये इयं धेनुः त्वया गृहीता तर्हि मां भक्षयित्वा क्षुधायाः शमनं कुरु। क्षुधा इत्युक्ते बुभुक्षा। अस्याः धेनोः वत्सः बालः, सः आश्रमे मातुः प्रतीक्षां करोति। अतः इमां विसृज मामेव भक्षय इति दिलीपः सिंहम् उक्तवान्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अन्वयरचनां पश्यामः। अत्र क्रियापदम् अस्ति प्रसीद। प्रसीद इति एक क्रियापदम् अस्ति। प्रसिद्ध इत्युक्ते अनुग्रहं करोतु इति अर्थे। प्रसीद बहु परिचितपदं प्रसीद। अनन्तरं शरणार्थमे आगच्छति तस्य रक्षणं एतत् सर्वं प्रसीद इति अर्थे। कः प्रसीद? त्वं। कीदृशः त्वं? सः त्वम्। अत्र संस्कृतस्य वैशिष्ट्यं सः अनन्तरं त्वं, सः अनन्तरं सोऽहम्, अहं, सर्वं ईदृश काम्बिनेशन् भवति। अत्र सः इत्युक्ते पूर्ववृत्तान्तं वदति। तादृशः सः। कीदृशः? भवान् शिवेन नियुक्तः, तस्य भोजनम् अन्ये किमपि न भवति, भवान् बुभुक्षार्थम् अन्यत्र न गच्छति, न अटति, अत्र एव सर्वदा तिष्ठति, सर्वं तादृशः सः इति अर्थे त्वम्। अनन्तरं कीदृश त्वं, सः त्वं, ईदृश विवरणं। किमर्थं प्रसीद? निर्वर्तयितुं प्रसीद। निर्वर्तयितुं, साधयितुं। कां निर्वर्तयितुं? शरीरवृत्तिं बुभुक्षां निर्वर्तयितुं। केन निर्वर्तयितुं? देहेन। कीदृशेन देहेन? मदीयेन देहेन, मम देहेन निर्वर्तयितुम्। अर्थः कः? मां खादतु, तेन कारणेन भवतः बुभुक्षायाः निवारणं करोतु इति अहं प्रार्थयामि। तदेव अत्र अर्थः। अनन्तरम् अन्य एक वाक्यमस्ति। अत्र क्रियापदमपि अस्ति, लोट् मध्ये अस्ति। विसृज्यतां, त्यजतां। केन विसृज्यतां? त्वया। कारणं भवान् एव तस्य उपरि आक्रमणं कुर्वन् अस्ति, अतः त्यजतां। का विसृज्यतां? धेनुः। कीदृशी धेनुः? इयं धेनुः, एषा धेनुः। पुनः कीदृशी? दिनावसानोत्सुक बालवत्सा,
तादृशीं धेनुं त्यजत। अनन्तरं कस्य धेनुः? महर्षेः धेनुः। अस्तु। मदीयेन देयेन शरीरवृत्तिं कृत्वा भवान् करोतु, अथवा कृत्वा न, अत्र भवान् करोतु। अनन्तरं भवान् महर्षेः इयं धेनुं त्यजतु इति एव अत्र तात्पर्यम्। अनन्तरं धेनोः विषये वदति। अत्र गोष्ठे महर्षेः गोष्ठे एकः वत्सः अस्ति, सः मातुः प्रतीक्षां कुर्वन् अस्ति इति अपि अत्र उक्तमस्ति। इदानीम् एकैकपदस्य विश्लेषणं कुर्मः। सः, तद् शब्दः, दकारान्तः, तद् शब्दः, प्रथमा विभक्ति एकवचनं, तद् पुल्लिङ्गः। अत्र सिंहस्य विषये इति कारणात् पुल्लिङ्गः। अनन्तरं त्वं, दकारान्तः युष्मत् शब्दः, पुल्लिङ्गः। अत्र पुल्लिङ्गे प्रयुक्तमस्ति, किन्तु युष्मत् शब्दः त्रिषु लिङ्गेषु समानरूपं स्वीकरोति, समानः अस्ति। अनन्तरम् अत्र प्रथमा विभक्ति एकवचनम्। अनन्तरं मदीयेन, अकारान्तः मदीयशब्दः पुल्लिङ्गः। मदीयेन तृतीया विभक्ति एकवचनं। शरीरवृत्तिं, समस्तपदं शरीरवृत्ति शब्दः इकारान्तः स्त्रीलिङ्गशब्दः, वृत्ति स्त्रीलिङ्गपदम्, इकारान्तः स्त्रीलिङ्गः, शरीरवृत्तिशब्दः द्वितीया विभक्ति एकवचनं। देहेन, देहशब्दः अकारान्तः पुल्लिङ्गः, देहशब्दः तृतीया विभक्ति एकवचनं। निर्वर्तयितुं, तुमन्तः, तुमन्तः इति कारणात् अव्ययं भवति। निर् उपसर्गः वृत्ति धातु, अनन्तरं तुमुन्, निर्वृत्ति तुमुन्, निर्वर्तयितुम्। अनन्तरं प्रसीद, प्र उपसर्गः, अनन्तरं षद् धातु। यद्यपि षद् धातु प्रयोगे सद् इति भवति, सीदति सीदन्ति इति भवति किल, सद् धातु। अनन्तरं तद् प्रेरणा मध्ये अस्ति, प्रसीद लोट्। त्वम् अत्र अस्ति, त्वं प्रसीद, अतः मध्यमपुरुषे एकवचनम्। अनन्तरं दिनावसानोत्सुकबालवत्स, आकारान्तः स्त्रीलिङ्गः, दिनावसानोत्सुकबालवत्स शब्दः। एषः शब्दः अत्र नन्दिन्याः विशेषणम्, अतः स्त्रीलिङ्गे भवति। प्रथमा विभक्ति एकवचनं। विसृज्यताम्, वि उपसर्ग, अनन्तरं सृज् धातु, कर्मणि प्रयोगे अस्ति। विसृज्यतां लोट् अपि प्रथमपुरुषे एकवचनम्। अनन्तरं धेनुः, उकारान्तः स्त्रीलिङ्गः, धेनुशब्दः, प्रथमा विभक्ति एकवचनम्। इयम्, इदं शब्दः, मकारान्तः इदं शब्दः, स्त्रीलिङ्गः, प्रथमा विभक्ति एकवचनम्। महर्षेः, महर्षि, महर्षि शब्दः, इकारान्तः महर्षि शब्दः, पुल्लिङ्गः, महर्षेः पुल्लिङ्गः, षष्ठी एकवचनम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् समासं पश्यामः।
मदीयेन मदीयेन अपि एक समस्तपदं मम अयं मदीयः षष्ठी तत्पुरुषः अनन्तरं मदीयः तेन कारणम् अत्र तृतीया एकवचने अस्ति इति कारणात् मदीयः तेन मदीयेन शरीरवृत्तिं शरीरस्य वृत्तिः वृत्तिः स्त्रीलिङ्गपदं शरीरवृत्तिः षष्ठी तत्पुरुषः अनन्तरं शरीरवृत्तिं द्वितीया विभक्ति एकवचने अस्ति शरीरवृत्तिः कमा ताम् इति द्वितीया विभक्तिं सूचयामः किमर्थम् अत्र ताम् इत्युक्ते स्त्रीलिङ्गपदम् इति अपि सूचना भवति शरीरवृत्तिः कमा ताम् शरीरवृत्तिम् अनन्तरं दिनावसानोत्सुकबालवत्स बहु पदानि सन्ति अत्र वयं कुर्मः दिनस्य अवसानं दिनावसानम् अवसानम् इति एण्ड् दिनस्य अवसानं दिनावसानं षष्ठी तत्पुरुषः दिनावसाने उत्सुकः दिनावसाने उत्सुकः अतः सप्तमी तत्पुरुषः अनन्तरं बालवत्सः बालश्च असौ वत्सः च बालवत्सः विशेषणपूर्वपद कर्मधारयः इदानीं कनेक्ट् करणीयम् अनन्तरम् एतत् कुत्र गच्छति धेनुं प्रति धेनोः विशेषणम् अतः बहुव्रीहि यावत्पर्यन्तं षष्ठी तत्पुरुषः सप्तमी तत्पुरुषः कर्मधारये सर्वम् आसीत् इदानीं कनेक्ट् करणीयं कारणम् एतत् पदं नन्दिन्याः धेनोः विशेषणम् अतः अर्थः अत्र दिनावसाने वा अथवा उत्सुकमध्ये अथवा बालवत्समध्ये न तिष्ठति अर्थः अत्र धेनुं प्रति गच्छति इति कारणात् बहुव्रीहिपदम् आनेतव्यम् अतः वयं कथं लिखामः दिनावसानोत्सुकः बालवत्सः यस्याः सा दिनावसानोत्सुक बालवत्सा इति रूपं मिलति बहुव्रीहिः अत्र किमपि सन्देहः अस्ति वा महोदय मदीयेन मम अयं भवान् उक्तवान् किल அது வந்து சம்பந்தார்த்தக தத்தித்தாந்தः वा षष्ठी तत्पुरुषः वा महोदय मम तद्धितपदं कारणं मम प्लस् च इति एक तद्धितप्रत्ययं योजयित्वा मदीयः इति पदं मिलति तद्धितमपि अत्र अन्यरीत्या एक वृत्तिः तद्धित अपि एक वृत्तिः समासमपि एक वृत्तिः अतः एतद् समासनम् इति चिन्तयति चेत् ईदृशं वयं कर्तुं शक्नुमः अतः मम प्लस् च इति एक तद्धितप्रत्ययं योजयित्वा मदीये इति वयं प्राप्नुमः तदा तद् तद्धितान्तः भवति तद्धितवृत्तिः भवति अत्र एतत् समासवृत्तिः भवति द्वयमपि वृत्तिः एव अस्माकम् इच्छानुसारम् अतः पुस्तके एतद् समासनम् इति न स्वीकृतवन्तः एतद् तद्धितम् इति स्वीकृतवन्तः किमपि भवतु एक वृत्तिः इत्युक्ते तस्य एक वाक्यं भवति वृत्तिवाक्यं तद् भवति एव अत्रापि इच्छानुसारम् अतः पुस्तके एतद् समासनम् इति न स्वीकृतवन्तः एतद् तद्धितम् इति स्वीकृतवन्तः द्वयोः मध्येपि विग्रहवाक्यं भवति प्रश्नं वा ரெண்டுத்துலயும் ஏதாவது ஒன்னு எழுதலாமா மகோதயா மம அயம் अष्टिभिः लिखितुं शक्यते वा द्वयमपि शुद्धम् अस्तु द्वयमपि शुद्धं वृत्तिद्वयम् अस्ति अत्र एक तद्धितवृत्तिः अस्ति अनन्तरं समासवृत्तिः अस्ति समासवृत्तिमिति स्वीकरोति चेत् एतत् पदं मम अयं मदीयः इति भवति षष्ठी तत्पुरुषः अथवा अहं तद्धितपदमिति स्वीकरोमि चेत् मम प्लस् च इति एक तद्धितप्रत्ययः मदीय इति भवति प्रश्नम् आं महोदय धन्यवादः अन्य किमपि सन्देहः अस्ति वा अस्तु अग्रे गच्छामः अनन्तरं
सुलभसमस्तपदं महर्षेः महान् च असौ ऋषिः च महर्षिः। अत्र प्रातिपदिकद्वयम् अस्ति। महत् प्रातिपदिकं ऋषिः इति प्रातिपदिकं, महत् प्रातिपदिकं तदेव महान् भवति। महत् प्रातिपदिकं प्रातिपदिकस्तरे वयम् आनय्य अनन्तरं वयं सन्धिं कृत्वा समस्तपदम् आनयामः किल। अत्र महत् प्लस् ऋषिः। महत् किं भवति, तत्र आदेशः अस्ति महा इति। महत् स्थाने महा, अत एव महापुरुषः सर्वं वदामः। महात्मा महा इति एकः आदेशः, महत् स्थाने महा इति आदेशः भवति। पुनः महा प्लस् ऋषिः अत्र गुणसन्धिः, आ प्लस् अर् भवति, अतः महर्षि इति पदप्राप्तिः। अत्र अस्माकं विग्रहवाक्यं कथं भवति इत्युक्ते महान् ऋषिः अथवा महान् च असौ ऋषिश्च इति विग्रहवाक्यं भवति, विशेषणपूर्वपदकर्मधारयः। अनन्तरं महर्षेः षष्ठीरूपं दर्शयितुं महर्षिः समस्तपदं तमा तस्य महर्षेः। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु, नो चेत् अग्रे गच्छामः। अत्र विशेषतया अर्थालङ्कारः नास्ति एव। अनन्तरं वृत्तम् उपजातिः, कारणं प्रथमपादः इन्द्रवज्रा, द्वितीयपादः अपि इन्द्रवज्रा। तद् प्रथम अक्षरं गुरुसंज्ञां प्राप्नोति, अतः इन्द्रवज्रा। देहेन दीर्घः अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति इति कारणात् पुनः इन्द्रवज्रा। अनन्तरं दिनावसान, अत्र दि ह्रस्व इति कारणात् लघुसंज्ञां प्राप्नोति इति कारणात् उपेन्द्रवज्रा। अनन्तरं विसृज्यतां वि अपि ह्रस्वः इति कारणात् लघुसंज्ञां प्राप्नोति इति कारणात् अत्र उपेन्द्रवज्रा। इन्द्रवज्रा इन्द्रवज्रा उपेन्द्रवज्रा उपेन्द्रवज्रा इति अत्र मिश्रणं जातम् इति कारणात् उपजातिः। अस्तु, अत्र किमपि सन्देहः अस्ति वा? नो चेत् वयम् अग्रिमश्लोकं पश्यामः। अग्रिमश्लोकः अहं पठामि। अथान्धकारं गिरिगह्वराणां दंश्रामयूकैः शकलानि कुर्वन् भूयस्स भूयेश्वर पार्श्ववर्ती किञ्चित् विहस्यार्थपतिं बभाषे। पुनः पठामि। अथान्धकारं गिरिगह्वराणां दंश्रामयूकैः शकलानि कुर्वन् भूयस्स भूयेश्वर पार्श्ववर्ती किञ्चित् विहस्यार्थपतिं बभाषे। पदविच्छेदं कुर्मः। अथ अन्धकारं गिरिगह्वराणां दंश्रामयूकैः शकलानि कुर्वन् भूयः सः भूतेश्वर पार्श्ववर्ती किञ्चित् विहस्य अर्थपतिं बभाषे। अथ अन्धकारम्, अत्र अकार अकार एक सवर्ण दीर्घसन्धि अस्ति। अनन्तरम् अन्धकारं गिरि, अत्र अनुस्वारसन्धिः। गिरिगह्वराणां पुनः अनुस्वारसन्धिः। दंश्रामयूकैः शकलानि कुर्वन्, अत्र विसर्गसन्धिः। अनन्तरं भूयस्स, पुनः अत्र विसर्गसन्धि। यद्यपि भूयस्स विसर्गः श्रूयते, किन्तु तत्र सकारः अपि वयं यदा वदामः भूयस्स इति सकार आदेशः अपि भवितुम् अर्हति। द्वयमपि शुद्धं। भूतेश्वर पार्श्ववर्ती किञ्चित् किञ्चित् विहस्य, अत्र जष्ट्वम् अस्ति, तकारस्थाने दकारः, जष्ट्वसन्धि। अर्थपतिम् अनुस्वारसन्धि बभाषे। दिलीपः उक्तवान्, इदानीं मम शरीरं स्वीकरोतु, तेनुं त्यजतु इति एक बार्टर् एक्स्चेञ्ज् कर्तुं सः इष्टवान्। तदेव प्रार्थितवान् अपि।
तस्य अनुग्रहं करोतु इति उक्तवान्। ईदृशं भवान् स्वीकृत्य अनुग्रहं करोतु इति बहु विनयभावेन, यद्यपि सः महाराजः, सः सिंहं प्रति, सिंह एक सामान्य प्राणी, किन्तु सः शिवस्य किङ्करः इति कारणात् बहु विनयेन सः प्रार्थनां कृतवान्। एतत् बाक्टर् इव मम शरीरं स्वीकरोतु, धेनुं त्यजतु इति सः प्रार्थितवान्। तदा सः किञ्चित् विहस्य, सः किञ्चित्, कः सिंहः एतत् श्रुत्वा किञ्चित् लघु हसनं कृतवान्। पूर्णहासः नास्ति, किञ्चित् विहस्य, लिटिल स्मैल। अतः कः इत्युक्ते किञ्चित् एतद् किं कृतवान्, परिहासं दृश्य तादृशम् आसीत् तस्य। अनन्तरं सः उक्तवान्, कम् उक्तवान्, अर्थपतिं बभाषे। बभाषे सर्वं लिट् उक्तवान् इत्यर्थे। अर्थपतिम् उक्तवान्, अर्थपति इत्युक्ते नृपं, दिलीपं, राजानम् उक्तवान्। अनन्तरं तदा यदा सः किञ्चित् हसितवान् किल सिंहः, तदा किं जातम् इत्युक्ते गिरिगह्वराणाम् अन्धकारं शकलानि अभवन्। शकलानि इत्युक्ते पीसस्। सः यदा हसनं कृतवान्, तस्य दन्ताः बहिः आगताः, बहिः आगताः इत्युक्ते दर्शनयोग्याः अभवन्, कारणं मुखम् उद्घाटितं जातं। तस्य दन्ताः बहु कान्तियुक्ताः, तेन कारणेन किरणाः बहिः आगच्छन्ति। तस्य किरणैः तस्य अन्धकारः दूरीकृतः। सायङ्कालः, अनन्तरं गुहा मध्ये अन्धकारः भवति, अनन्तरं गिरिगह्वराणां, तत्र गुहा मध्ये एक सब गुहा अपि अस्ति। अत्र लेफ्ट् मध्ये एक गुहा, रैट् मध्ये एक गुहा, पुरतः एक गुहा, तादृश गुहाणां समूहः अत्र अस्ति। तत्र सा प्रविष्टवती। अनन्तरं यदा सिंहः किञ्चित् हसितवान्, तस्मिन् समये तस्य मुखात् दन्ताः बहिः दृष्टाः। तेन तेषां कारणेन किरणाः गुहा मध्ये विद्यमान नाशं अन्धकारस्य कुर्वन्ति स्म। इति अत्र कविः वर्णयति। प्रश्नम्। अनन्तरम् अत्र भूतेश्वर पार्श्ववर्ती सिंहः। सिंहः कः? सः किङ्करः। किङ्करः इत्युक्ते शिवस्य समीपे भवति सः, कारणं शिवस्य सेवां करोति किल। अतः सः भूतेश्वरः इत्युक्ते अत्र भूतानाम् ईश्वरः शिवः, शिवस्य पार्श्ववर्ती, तस्य पार्श्वे सः सर्वदा भवति इति कारणात् शिवस्य पार्श्ववर्ती सिंहस्य विशेषणं। तादृश सिंहः भूयः बभाषे, पुनः वदति स्म। किं वदति? अग्रिमश्लोके। इदानीम् अस्मिन् श्लोके दिलीपस्य वाक्यं श्रुत्वा सिंहः उक्तवान्, किं कृत्वा उक्तवान्? किञ्चित् हसित्वा, परिहासरीत्या हसित्वा, यदा सः हसनं कृतवान्, तदा तस्य मुखे विद्यमान कान्तियुक्ताः इति कारणात्, तस्य प्रकाशः आगतः इति कारणात् अन्धकारः चूर्णी जातः। अन्धकारः नास्ति, अन्धकारस्य शकलानि कुर्वन्, पीस् खण्डनं जातं। कस्य? अन्धकारस्य खण्डनम्। इत्युक्ते अन्धकारः नष्टः, प्रकाशः आनीतवन्तः कैः? अत्र दंष्ट्रा मयूकैः। मयूकः इत्युक्ते अत्र किरणानि, किरणाः, मयूकः। दंष्ट्रा इत्युक्ते एक कार्निवोरस्, सिंह इव कार्निवोरस् प्राणी भवति चेत् तस्य दंष्ट्रा भवति, सिंहपल्। तद् प्राणी तस्य किं करोति, मारयति, अनन्तरं त्वक् तस्य कर्तनं करणीयम्। एतत् सर्वं
तेन द्वारा भवति। सामान्य मनुष्याणां तादृश दन्तः न भवति दंष्ट्रा, किन्तु एतदपि कार्निवर्स् तेषां मृगाणां भक्षणं ये कुर्वन्ति तेषां अतः दंष्ट्रा इति दन्तः इति वयं स्वीकर्तुं शक्नुमः। अतः सायङ्कालः गुहा अन्धकारे आसीत्। सिंहः दिलीपस्य वचनं श्रुतवान्। सिंहः कीदृशसिंहः इत्युक्ते सः शिवस्य किङ्करः। सः सिंहः दिलीपः किम् उक्तवान्, मम शरीरं स्वीकरोतु, धेनोः शरीरं त्यजतु इति तद् श्रुतवान्। तदनन्तरं पुनः पूर्वं सः भाषणं कृतवान् एव। सः सिंहः पूर्वं सः किम् उक्तवान् इत्युक्ते अहं सामान्य सिंहः न, शिवस्य किङ्करः, मम नाम कुम्भोदरः, सर्वं सः उक्तवान्। इदानीं भूयः एगैन् सः बभाषे उक्तवान्। किम् उक्तवान् अग्रिमश्लोके यदा सः आसनं कृतवान् तस्मिन् समये तस्य दंष्ट्राः बहिः दर्शिताः अभवन्। ते सर्वे कान्तियुक्ताः। अतः अत्र गिरिगह्वराणां मध्ये विद्यमान अन्धकारः नष्टः जातः। शकलानि कुर्वन् पीसस् कृतवान् इत्युक्ते नष्टः जातः इति अर्थे। अत्र किमपि सन्देहः अस्ति वा? किमपि एकपदं न अवगच्छामि। गह्वरः इत्युक्ते गुहा, केव्। गिरिगह्वरः गिरिमध्ये विद्यमान गुहा। अस्तु, अग्रे गच्छामः वा? अत्र अन्वयः अस्ति, पुस्तके दत्तमस्ति, अहम् एकवारं पठामि। अथ गिरिगह्वराणाम् अन्धकारं दंष्ट्रामयूकैः शकलानि कुर्वन् सः भूतेश्वर पार्श्ववर्ती किञ्चित् विहस्य अर्थपतिं भूयः बभाषे। प्रतिपदार्थः। अथ तदनन्तरं किं, दिलीपस्य वचनं श्रुत्वा बभाषे उक्तवान्, सिंहः उक्तवान्, भूतेश्वर पार्श्ववर्ती, वर्तिन् प्रातिपदिकं, गुणिन् गुणि, भूतेश्वर पार्श्ववर्तिन् पुल्लिङ्गपदम् इति कारणात् भूतेश्वर पार्श्ववर्ती, शिवस्य समीपे तिष्ठति सः, शिवस्य किङ्करः कुम्भोदरः। शकलं खण्डः पीस्, शकलं शकलानि कुर्वन्, शत्रन्तपदं कृ प्लस् शत्रु कुर्वत् प्रातिपदिकं कुर्वन्, शकलानि कुर्वन् खण्डयन्, श्रेडिङ्ग् इन्टु पीसस्, नैट् अन्धकारः। दंष्ट्रः शार्प् इति कारणेन दंष्ट्राः मयूकैः कान्तिभिः किरणैः, मयूकाः किरणाः, अन्धकारः तिमिरं तमः, गिरिगह्वराणां पर्वतगुहाणां, गह्वरम् इत्युक्ते गुहा केव्, विकस्य वि प्लस् वि उपसर्ग, वि प्लस् हस् प्लस् ल्यप्, उपसर्ग अस्ति इति कारणात् तत्र ल्यप् भवति, त्वा न भवति। मन्दहासं कृत्वा, जेंटल स्माइल इति अर्थे, किञ्चित् विहस्य, आ स्माइल इन सेंस ऑफ मॉकिंग। भूयः पुनरपि, भूयः इत्युक्ते पुनरपि इति अर्थः भवति। भूयः इत्युक्ते बहु इति अर्थे भवति। अत्र पुनरपि इति अर्थे भूयः। अर्थपतिः नृपः बभाषे, माश् धातु लिट्, लिट् इत्युक्ते भूतकाल प्रथमा विभक्ति, प्रथम पुरुष एकवचनं, प्रथम पुरुष एकवचनं, भाषते तस्यैव लिट् रूपम्। अस्तु, अत्र पुस्तके तात्पर्यं दत्तमस्ति, अहं तात्पर्यं पठामि। दिलीपः यदा मदीयं जीवं दत्त्वा धेनुं रक्षामि इति सूचितवान्, तदा तस्य वचनं श्रुत्वा सिंहः अहसत्। यदा सः हसितवान् तदा तस्य दंष्ट्राणां प्रभा प्रसृता अभवत्।
सा प्रभा गिरेहे गुहानाम् अंधकारं सर्वं चूर्णीकुर्वती इव भासते स्म। ततः सिंहः किञ्चित् हसित्वा उक्तवान्। सः अग्रिमश्लोके वदति, किं वदति इत्युक्ते अल्पस्य कृते बहु हातुम् इच्छति इति। सामान्यविषयः एका धेनुः, तस्य कृते भवान् स्वस्य शरीरं दातुम् इच्छति, भवान् विचारमूढः इति अग्रे वदति। अतः एव किञ्चित् मन्दहासं करोति स्म सिंहः अस्मिन्। He was mocking at him. अरे कीदृश भाषणं करोति या एक सामान्य धेनुः, तस्य कृते भवान् महाराजः स्वस्य शरीरं ददामि इति वदति वा? भवान् मूर्खः इति अर्थे अग्रिमश्लोके सिंहः वदति। अतः एव माकिङ्ग् सेन्स् मध्ये मन्दहासः कृतः सिंहेन। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् अन्वयरचनां कुर्मः। अन्वयरचना इदानीं श्लोकं स्वीकुर्मः। अस्तु, अत्र क्रियापदं बबाषे। बबाषे इत्युक्ते उक्तवान्, लिट्। यदा डब्लिङ्ग् भवति तदा लिट् इति द्रष्टुं शक्नुमः। कः बबाषे? सः बबाषे। सः अत्र अस्ति। सः इत्युक्ते कः? सः सिंहः एव। कीदृशः सः? भूतेश्वर पार्श्ववर्ती। पुनः कीदृशः? कुर्वन्। किं कुर्वन्? शकलानि कुर्वन्। कं शकलानि कुर्वन्? अन्धकारं शकलानि कुर्वन्। केषाम् अन्धकारं? गिरिगह्वराणां। कैः कुर्वन्? दंश्रामयूकैः किरणैः। स्वस्य दन्तानां किरणैः। किं कृत्वा बबाषे? विहस्य। कथं विहस्य? किञ्चित् विहस्य। कदा बबाषे? भूयः, पुनः भूयः सः बबाषे। कम् उद्दिश्य बबाषे? अर्थपतिम् उद्दिश्य। अर्थपति इत्युक्ते नृपः। अर्थपतिम् उद्दिश्य, दिलीपम् उद्दिश्य। दिलीपम् उद्दिश्य सिंहः बबाषे। तावदेव अत्र अस्ति। अनन्तरम् अत्र कविः इति कारणात् किञ्चित् वर्णनमपि ददाति। अत्र सिंहस्य विषये अपि विशेषणमस्ति। अनन्तरं सः यदा असनं करोति तदा अत्र गुहायां किं जातम् इति अपि वर्णयति। एतत् सर्वं वर्णनमपि अस्ति अत्र। अस्तु, अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् वयम् अग्रे गच्छामः। एकैक पदविश्लेषणं कुर्मः। पदविश्लेषणम् अथ एक अव्ययम्। अतः किं सूचयति इति अनन्तरम् इति सूचयति। पूर्वं सः उक्तवान् किल, दिलीपः, मम शरीरं स्वीकरोतु, धेनुं त्यजतु इति। तद् श्रुत्वा इति अर्थे अथ। अनन्तरम् अन्धकारम्। अन्धकारशब्दः अकारान्तः पुल्लिङ्गः, अन्धकारशब्दः द्वितीयविभक्ति एकवचनम्। अनन्तरं गिरिगह्वराणां। गिरिगह्वरशब्दः अकारान्तः, गह्वरं नपुंसकलिङ्गपदम्। अतः अकारान्तः नपुंसकलिङ्गः गिरिगह्वरशब्दः षष्ठी बहुवचनम्। दंश्रामयूकैः। दंश्रामयूकः अतः पुल्लिङ्गशब्दः। दंश्रामयूक अकारान्तः दंश्रामयूकशब्दः पुल्लिङ्गः तृतीयविभक्ति बहुवचनम्। शकलानि। शकलं नपुंसकलिङ्गपदम्। शकलं, शकले, शकलानि। अतः अकारान्तः नपुंसकलिङ्गः शकलशब्दः द्वितीयविभक्ति बहुवचनम्। अतः यद्यपि
समानरूपं भवति। शकलानि प्रथमाविभक्तिमध्येपि शकलानि, द्वितीयाविभक्तिमध्येपि शकलानि। अत्र कर्म भवति इति कारणात् शकलानि द्वितीयाविभक्तिमध्ये अस्ति, कर्म इति कारणात्। अनन्तरं कुर्वन्, कुर्वत् प्रातिपदिकं। तकारान्तः पुल्लिङ्गः कुर्वत् शब्दः प्रथमाविभक्ति एकवचनम्। ऊयः, ऊयः एक अव्ययम्। अनन्तरं सः तद् शब्दः। दकारान्तः तद् शब्दः प्रथमा विभक्ति एकवचनं पुल्लिङ्गः। अनन्तरं भूतेश्वर पार्श्ववर्तिन् प्रातिपदिकं। गुणिन् गुणि, रोगिन् रोगी। भूतेश्वर पार्श्ववर्ती तस्य प्रातिपदिकं भूतेश्वर पार्श्ववर्तिन्। नकारान्तः भूतेश्वर पार्श्ववर्तिन् शब्दः पुल्लिङ्गः प्रथमाविभक्ति एकवचनं। किञ्चित् अव्ययं। विकस्य पुनः अव्ययं लबन्त इति कारणात् अव्ययं भवति। वि प्लस् हस् प्लस् लेप्। अनन्तरम् अर्थपतिम्, अर्थपति शब्दः इकारान्तः पुल्लिङ्गः। अर्थपति शब्दः द्वितीयविभक्ति एकवचनं। बबाषे, बाष् धातुः आत्मनेपदी, बाष् धातुः आत्मनेपदी। लिट् भूतकारार्थे लिट्। प्रथमपुरुषः एकवचनं बबाषे। अनन्तरम् अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयं महोदय वदतु। अर्थपतिः इत्युक्ते नृपति, नृपतिः। आम्, अर्थानां पतिः नृपतिः, राजा सर्वम् अर्थपतिः। अस्तु। राजा इति अर्थे, नृपति इति अर्थे अर्थपतिः। दिलीपस्य विशेषणम्। अस्तु अस्तु महोदय, धन्यवादः। अन्धकारम्, अन्धं करोति इति अन्धकारः उपपदसमासः। तम् अन्धकारः, तम् अन्धकारम्। अनन्तरं गिरिगह्वराणां, गिरेः गह्वराणि, गिरिगह्वराणि षष्ठी तत्पुरुषः। अनन्तरं तत्र षष्ठी बहुवचनं दर्शनीयम्। अतः गिरिगह्वराणि कमा तेषां, गिरिगह्वराणां। नपुंसकलिङ्गे षष्ठी बहुवचनं तेषाम्। अनन्तरं दंष्ट्रामयूकैः, दंष्ट्राणां मयूकाः, दंष्ट्रामयूकाः षष्ठी तत्पुरुषः। दंष्ट्रा इत्युक्ते दन्तः, दंष्ट्रामयू, मयूकः इत्युक्ते किरणः, स्पार्क्लिङ्ग् ब्रैट्नेस्। ये सर्वम् इदानीं दन्त पेस्ट् ये जनाः अड्वर्टैस् कुर्वन्ति किल, तादृशं दंष्ट्रामयूकाः। अनन्तरं दंष्ट्रामयूकाः तैः, दंष्ट्रामयूकैः तृतीया बहुवचनं सूचयितुं तैः। सर्वं कविकल्पना। भूतेश्वर पार्श्ववर्ती, भूतानाम् ईश्वरः भूतेश्वरः। पञ्चभूतानि भवन्ति किल, तेषाम् ईश्वरः शिवः। भूतानाम् ईश्वरः भूतेश्वरः। पार्श्वे वर्तते इति पार्श्ववर्ती उपपदसमासः। अत्र यः कोऽपि पार्श्वे तिष्ठति चेत् सः पार्श्ववर्ती भवति वा इत्युक्ते न। कारणं यद्यपि एतत् शुद्धमेव उपपदसमासः इति वयं स्वीकुर्मः। इदानीं यदा प्रधानमन्त्री आगच्छति, रोड् शो भवति, तदा यः कोऽपि तस्य समीपे स्थित्वा फोटो स्वीकर्तुं शक्नोति, सर्वं भवति एव। हैण्ड्शेक् करोति, सः पार्श्ववर्ती भवति वा? न भवति। अन्य सामान्यतया प्रधानमन्त्री समीपे एव तस्य गन्तुम् अनुमतिः न मिलति।
अनन्तरं तस्य समीपे सः पार्श्वे स्थातुं कस्य अनुमतिः भवति वा? न भवति एव। अतः तादृशजनाः एव पार्श्ववर्ती, गृहमन्त्री भवतु, रक्षामन्त्री भवतु, अन्यमन्त्रीजनाः भवतु, तेषां भवितुमर्हति। अतः एतद् अन्यरीत्या एतस्य विग्रहं लिखामः। पार्श्वद्वयं भवति किल, अतः पार्श्वयोः वर्तितुं शीलम् अस्य अस्ति इति पार्श्ववर्ती। अतः शीलम् अस्य अस्ति इति तस्य अर्हता अस्ति इति अर्थे। अतः पार्श्ववर्ती एषः कुम्भोदरः नियुक्तः, तस्य सेवकः किङ्करः, अतः सः पार्श्ववर्ती। ईदृशमपि लेखितुं शक्नोति, अथवा सामान्यतया पार्श्वे वर्तते इति पार्श्ववर्ती तदपि अङ्गीकुर्वन्ति। इतोपि गभीरतया वक्तव्यं चेत् पार्श्वयोः वर्तितुं शीलम् अस्य अस्ति इति पार्श्ववर्ती, तदपि उपपदसमासः एव। कारणम् अत्र क्रियापदमस्ति विग्रहवाक्ये भूतेश्वर। इदानीम् अत्र पदं भूतेश्वर पार्श्ववर्ती, भूतेश्वर वयं प्राप्तवन्तः, पार्श्ववर्ती वयं प्राप्तवन्तः, पुनः मेलनं कुर्मः। भूतेश्वरस्य पार्श्ववर्ती पुनः षष्ठी तत्पुरुषः। अर्थपतिम्, अर्थस्य पतिः अर्थपतिः, अर्थपतिः कमात्तम् अर्थपतिम्, पुनः षष्ठी तत्पुरुषः। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् वयम् अग्रे गच्छामः। इदानीम् अत्र अलङ्कारः, अर्थालङ्कारः नास्ति। अनन्तरं वृत्तं पश्यामः चेत् अत्र उपजाति आरम्भे आ अस्ति, आ इति कारणात् अत्र उपेन्द्रवज्र, अनन्तरम् इन्द्रवज्र इन्द्रवज्र इन्द्रवज्र, अतः उपजाति मिश्रणं जातम् इति कारणात्। अथान्धकारम् अकारः ह्रस्व लघुसंज्ञां प्राप्नोति इति कारणात् उपेन्द्रवज्र। दंष्ट्रामयूकैः, अत्र दकारः ह्रस्व किन्तु परे दम् अनुस्वारः अस्ति, अतः गुरुसंज्ञां प्राप्नोति। दम्मिषु दंशा संयुक्ताक्षरमस्ति, सर्वमस्ति, अतः गुरुसंज्ञां प्राप्नोति। द्वितीयपादस्य प्रथमाक्षरम्, अतः इन्द्रवज्रः भवति। भूयः दीर्घः इति कारणात् तदपि गुरुसंज्ञां प्राप्नोति। दंष्ट्र मध्ये अनुस्वारः अपि अस्ति, दंष्ट्र अनुस्वारः अस्ति, अनन्तरं संयुक्ताक्षरमस्ति, अतः निश्चयेन गुरुसंज्ञामेव प्राप्नोति। दंष्ट्रमयूकः दंष्ट्र। अनन्तरं भूयः पुनः तद् दीर्घ इति कारणात् गुरुसंज्ञां प्राप्नोति, अतः इन्द्रवज्रः। अनन्तरं किञ्चित्, यद्यपि की ह्रस्व परे संयुक्ताक्षरमस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति, इन्द्रवज्र। उपेन्द्रवज्र इन्द्रवज्र इन्द्रवज्र मिश्रणम् इति कारणात् उपजातिवृत्तम्। अस्तु, किमपि अत्र सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयं समापयामः। समापयामः वा? अहं बहिः आगच्छामि। महोदय, भूतेश्वर पार्श्ववर्तियोड पर्यायपदं வந்து शिवस्य सेवकः लेखितुं शक्यते वा महोदय? शिवस्य सेवकः लेखितुं शक्नोति एव। अस्तु, अन्य किमपि सन्देहः अस्ति वा? पार्श्ववर्ती इत्युक्ते पार्श्वे तिष्ठति इति अर्थे, अतः सेवकः एव पार्श्वे तिष्ठति, अतः कुम्भोदरः एव अत्र लक्षितविषयः। अन्य किमपि सन्देहः अस्ति वा? नो चेत् वयं शान्तिमन्त्रं वदामः वा? कृपया शान्तिमन्त्रं वदति वा? Sir, 1 minute. Exam is in Paricha, 1 month exam is coming. Can you throw some advice or
how to approach the Parisha, because time is only 3 hours and portions are very big. Wherever I have to write in detail all those, some idea can you give us? What idea? I have sent all these, question papers. Yeah, question paper you have sent it. I have seen that Yes. question paper also. So what is your advice on how to approach the exam? See, you have to see how many marks are there. So based on the marks, for 1 mark you don't spend 1 hour. Okay. So based on that, you know how much time you can spend there. So you have to balance that. That's all. And you should write what is asked for. इदानीं वयं तु अत्र रामायणे बहु विषयान् वयं दृष्टवन्तः. तत्र किं पृच्छन्ति इति पश्यतु, तावदेव लिखतु. पूर्णतया सर्वम् अत्र आकाङ्क्षा पद्धतिं न पृच्छन्ति चेत् तद् न लिखतु. अत्र केवलं तात्पर्यम् अनन्तरं समस्तपदं लिखतु इति वदति चेत् केवलं तात्पर्यं लिखतु, अथवा केवलम् अन्वयं लिखतु, अथवा अत्र विद्यमानसन्धिविषये लिखतु इति वदति. सन्धिविषये यत् पृष्टं तदेव लिखतु. एक श्लोकः प्राप्तः, अहं सर्वं जानामि इति कारणात् तत्र एव 1 घण्टा लिखति चेत् अनन्तरं कष्टाय भवति. अनन्तरं पुनः सर्वदा एक इण्डिकेटर्, अत्र अङ्कः कति अङ्काः मिलन्ति, अतः तादृशं डिवैड् करणीयम्. एकैक अङ्कनिमित्तं कियान् निमिषः अहं दातुं शक्नोमि इति एक रेञ्ज् करणीयमेव. सामान्यतया एकश्रमेव न भवति. कारणं व्याकरणं सर्वं बहु सुलभम्. अनन्तरं अत्र वयं तत्र भवतः किमपि चाय्स् एव नास्ति. एतत् तद्धितपदं वा एतत् मेलनं करोतु, एतत् सर्वं करोतु चेत् तत्र किं नास्ति, किमपि नास्ति. तद् यदा उक्तं तदा करोतु. कुत्र भवतः श्रद्धा आवश्यकी इत्युक्ते यदा किमपि पद्यं लिखतु तस्य विषये, अथवा किमपि एक रचनां करोतु, लेखं लिखतु इति वदति चेत् तत्र कति अङ्काः सन्ति, अतः तेन कारणेन कियान् कालः अहं लेखितुं शक्नोमि, सर्वं किञ्चित् दृष्ट्वा कुर्मः चेत् पर्याप्तं भवति. ओके सर, थैंक यू. अस्तु, अन्ये किमपि सन्देहः अस्ति वा? अभ्यासेन शीघ्रं वयं कर्तुं शक्नुमः. पुनः पुनः अभ्यासः करणीयः. तन्निमित्तमेव 6 पत्राणि अहं दत्तवान्. एकवारम् उपविश्य यदा परीक्षां लिखामि तादृशचिन्तनेन लिखतु. तदा भवतः एक किञ्चित् अभ्यासः भवति एव. कियान् समयः अहम् एतस्य उत्तरार्थं स्वीकृतवान्, तद् अधिकं वा न्यूनं वा सर्वं भवति एव. अड्जस्ट् कर्तुं शक्नोमि. अनन्तरं यत् स्पष्टं स्फुरति तत्सर्वं लिखतु. तदा अस्माकं यदपि भवति, किं भवति, एक धैर्यं भवति. अनन्तरं सर्वं शीघ्रं स्फुरति एव. आरम्भे एव कष्टं स्वीकृत्य तत्रैव तिष्ठति चेत् कष्टाय भवति. अतः नार्मल् अप्रोच् यत् वयं जानीमः तत् सर्वं प्रथमं फिनिश् कुर्मः. तदनन्तरं यत्र अस्माकं किञ्चित् सन्देहः अस्ति तत्र वयं प्रविशामः. तस्मिन् समये कदाचित् स्फुरति, स्वयं स्फुरति, कदाचित् किमपि शान्तिः अस्ति. वयं इदानीं टेन्शन् मध्ये न स्मः इति कारणात् तद् अस्माकं लाभाय एव भवति. अस्तु, अन्ये किमपि सन्देहः अस्ति वा? अस्तु, वयं शान्तिमन्त्रं वदामः वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ. गुरुभ्यो नमः.